आदौ कर्म प्रसङ्गात् कलयति कलुषम् मातुकुक्षौ स्थितम् माम् विण्मूत्रामेध्यमध्ये क्वथयति निधराम् जाठरो जातवेदाः। यद्यद्वै तत्र दुःखम् व्यधयति नितराम् शक्यते केन वक्तुम् क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। बाल्ये दुःखातिरेकान्मललितवपुः सन्न्यपाने पिपासुः नोशक्तश्चेन्द्रियेभ्यो भवमलजनिता जन्तवो माम् स्तुतन्ति। नानारोगादिदुःखाद्दुरितपरवशः शङ्करम् न स्मरामि क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। प्रौढोऽहम् यौवनस्थो विषयविषधरैः पञ्चभिर्मर्मसन्धौ दष्टो नष्टो विरः सुधनयुवति स्वादसौख्ये निषण्णः। शैवे चिन्ताविहीनम् मम हृदयमहो मानगर्वाधिरूढम् क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। वार्धक्ये चेन्द्रियाणाम् विकलगतिमतश्चाधिदैवाधितापैः प्राप्तैर्रोगैर्वियोगैर्व्यसनकृशतनोर्ज्ञप्तिहीनम् च दीनम् मिथ्यामोहाभिलाषैर्भ्रमति मम मनोर्धूर्जडेर्ध्यानशून्यम् क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। स्नात्वा प्रत्यूषकाले स्नपनविधिविधौ नाहृतम् गाङ्गतोऽयम् पूजार्थम् वा कदाचित् बहुदरगहने खण्डबिल्वीदलम् वा नानीता पद्ममाला सरसि विकसिता गन्धपुष्पैः स्वदर्थम् क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। दुग्धैर्मध्वाद्ययुक्तैर्दधिगुडसहितैः स्नापितम् नैव लिङ्गम् नो लिप्तम् चन्दनाद्यैः कनकविरचितैः पूजितम् न प्रसूनैः धूपैः कर्पूरदीपैर्विविधरसयुतैर्नैव भक्ष्योपहारैः क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। नो शक्यम् स्मार्तकर्म प्रतिपदगहने प्रत्यवायाकुलाढ्ये श्रौदेवार्था कथम् मे द्विजकुलविहिते ब्रह्ममार्गानुसारे तत्त्वे ज्ञाते विचारे श्रवणमननयो किम् निदिध्यासितव्यम् क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। ध्यात्वा चित्ते शिवाख्यम् प्रचुरधनम् नैव दत्तम् द्विजेभ्यः हव्यम् ते रक्षसङ्ख्यैर्हुतवकवदने नार्पितम् बीजमन्त्रैः नो तप्तम् गाङ्गतीरे व्रतजपनियमे रुद्रजाप्यम् न जप्तम् क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। नग्नो निःसङ्गशुद्धस्त्रिगुणविरहितो द्वन्द्वमोहान्धकारः नासाग्रन्यस्तदृष्टिर्विदितभवगुणो नैव दृष्टः कदाचित्। उन्मन्यावस्थया त्वाम् विगतगतिमतिः शङ्करम् न स्मरामि क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। स्थित्वार्थाने सरोजे प्रणवमयुमरुत्कुन्विधे सूक्ष्ममार्गे शान्ते स्वान्ते प्रलीने प्रकटितविभवे दिव्यरूपे शिवाख्ये लिङ्गाग्रे ब्रह्मवाक्ये सकलतनुगतम् शङ्करम् न स्मरामि क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। हृद्यम् वेदान्तवेद्यम् हृदयसरसिजे दीप्तमुद्यत्प्रकाशम् सत्यम् शान्तम् स्वरूपम् सकलमुनिमनः पद्मषण्डैकवेद्यम्। जाग्रत्स्वप्ने सुषुप्तौ त्रिगुणविरहितं शङ्करं न स्मरामि। क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। चन्द्रोद्भासितशेखरे स्मरहरे गङ्गाधरे शङ्करे सर्पैर्भूषितकण्ठकर्णविवरे नेत्रोत्थवैश्वानरे दन्दित्वकृतसुन्दराम्भरधरे त्रैलोक्यधारे हरे मोक्षार्थं कुरु चित्तवृत्तिममलाम् अन्यैस्तु किं कर्मभिः। किं यानेन धनेन वाजिकरिभिः प्राप्तेन राज्येन किम् किं वा पुत्रकलत्रमित्रपशुभिर्देहेन गेहेन किम्। ज्ञात्वैतत्क्षणभङ्गुरं सभदिरे त्याज्यं मनो दूरतः स्वात्मार्थं गुरुवाक्यतो भज भज श्रीपार्वतीवल्लभम्। पौरोहित्यं रजनिचरितं ग्रामणीत्वं नियोगः माढापत्यं ह्यनृतवचनं साक्षिवादः परान्नम् ब्रह्मद्वेषः खलजनरतिः प्राणिनां निर्द्वयत्वम् मा भूदेवं मम पशुपते जन्म जन्मान्तरेषु। आयुर्नश्यति पश्यतां प्रतिदिनं याति क्षयं यौवनम् प्रत्यायान्ति गताः पुनर्न दिवसा कालो जगद्भक्षकः। लक्ष्मीस्तोयतरङ्गभङ्गचपला विद्युच्चलं जीवितम् तस्मान्मां शरणागतं करुणया त्वं रक्ष रक्षाधुना।